हरि ओम। नमोस्तु रामाय सलक्ष्मणाय दिव्ये चित्तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जेत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्य कृष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। ओम चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। श्रीगुरुचरणकमलेभ्यो नमः। अद्य अस्मिन् व्याख्याने समुपस्थिताः तत्तच्छास्त्रनिष्णाताः पंडितधौरेयाः विद्वांसः एवञ्च संस्कृतं भारतमिति पटलस्य संयोजकाः शिक्षाशास्त्रविशारदाः अस्माकं मित्रमणयः आचार्याः महाभागाः एवञ्च अन्येपि अस्माकं शुभचिन्तकाः छात्राः प्रतिस्पर्धिनः प्रतिभागिनः श्रोतारः भगिन्यः छात्रश्च अत्र संस्कृत भारतमिति आमुखपटले समवेतानां सर्वेषां संस्कृतज्ञानां संस्कृतसमुपासकानां विद्वत्तल्लजानां विदुषाम् अहं हृदयेन आभारं स्वागतञ्च प्रकटयामि। यद्भवन्तः सर्वेपि पारम्परिकशास्त्रं श्रोतुं भवन्तः अत्र समागताः सन्ति। मन्येऽहं भवतां साहाय्येन इदं कर्म अस्माभिः प्रतिदिनम् अनुष्ठीयते। यदि भवतां संस्कृतज्ञानां संस्कृतसंरक्षकानां विदुषां साहाय्यं न स्यात् तदा मन्येऽहं पारंपरिकशास्त्रस्य तादृशं संरक्षणं न स्यात् यादृशं संरक्षणम् अपेक्षितं भवति। अतः भवन्तः सर्वेपि धन्यवादार्हाः यत् समयेन भवन्तः सर्वे समुपस्थिताः। ये ये यत्र समवेताः तेषां सर्वेषाम् अहं पुनः पुनः स्वागतं व्याहरामि एवं च प्रकृतम् अनुसरामि यदर्थमहम् अत्र समुपस्थितोऽस्मि। अद्य भवन्तः जानन्त्येव यदद्य दिनद्वयात् अकथितञ्च सूत्रम् आश्रित्य अस्माभिः व्याख्यानं क्रियते। अद्य तमेव सूत्रम् आश्रित्य शेखरोक्तदिशा सिद्धान्तकौमुद्याः प्रतीकमुद्धृत्य यत्किमपि व्याख्यानं जातं तत्सर्वम् अस्माभिः अद्य व्याख्यानं करिष्यते क्रियते च। तत्र सिद्धान्तकौमुद्यां सर्वैः विद्वद्भिः अधीतम् अकथितञ्च सूत्रविषये अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञकं स्यात् इति सामान्यतया इयं वृत्तिः सिद्धान्तकौमुद्यां समागता वर्तते। अस्यां वृत्तौ दीक्षितेन मनोरमायां संशोधनं विहितं किमपि अपूर्वं विलक्षणं वृत्तेः संशोधनं दीक्षितेन कृतं तच्चेदम् अपादानादि विशेषैः अविवक्षितं संबन्धत्वेन विवक्षितं यत् कारकं तत्कर्मसंज्ञकं स्यात् इति दीक्षितोक्ता वृत्तिः प्रौढमनोरमोक्तदिशा इयं वृत्तिः दीक्षितोक्ता वर्तते। किन्तु कारकशेखरकारेण नागेशभट्टेन वृत्तिः तावत् नूतना लिखिता अतएव प्रौढस्य सम्प्रति लिख्यते।
समग्रस्यापि कारक प्रकरणस्य नूतना वृत्तिः अस्माभिः निर्मिता। शेखरोक्त दिशा अकहितंच सूत्रस्य का वृत्तिः ताम वृत्तिम अहम भवतां पुरतः उपस्थापयामि। नागेश भट्टः सूत्रस्य अर्थम इदानीं करोति। अपादानादि विशेषैः अविवक्षितं कारकत्वेन विवक्षितं कर्मत्वेन विवक्षितं यत् कारकं तत् कर्म संज्ञकं स्यात् नागेशाभिमता वर्तते। तर्हि दीक्षित मतानुसारिणी वृत्तिः मया उक्ता नागेश मतानुसारिणी च वृत्तिः इदानीं मया उक्ता। मन्येऽहं भवद्भिः सर्वैः अवगतं वृत्तिद्वयं सूत्रस्य वृत्तिद्वयं गृहीत्वा सिद्धान्तकौमुद्यां मतद्वयं गृहीत्वा सिद्धान्तकौमुद्यां दीक्षितस्तावद् वदति अपादानादि विशेषैः अविवक्षितं कारकं कर्म संज्ञकं स्यात् इति सामान्या वृत्तिः दीक्षितेन सिद्धान्तकौमुद्याम् उक्ता इयं वृत्तिः। किन्तु तत्र कर्मत्वेन विवक्षितत्वे इदं सूत्रं प्रवर्तते संबंधत्वेन विवक्षायां वा इदं सूत्रं प्रवर्तते इति दीक्षितेन सिद्धान्तकौमुद्यां किमपि नोक्तं। किन्तु मनोरमायां प्रौढमनोरमायां दीक्षितस्तावद् वदति अकहितंच सूत्रस्य प्रवृत्ति बीजं संबंधत्व विवक्षायाम् इदं सूत्रं प्रवर्तते यस्य कस्यापि कारकस्य अविवक्षा भवति अपादानत्वादि विशेषस्य कारकस्य यत्र अविवक्षा भवति एवं च तस्य पदार्थस्य क्रियान्वयित्वेन संबंधत्वेन विवक्षा भवति तस्यां परिस्थितौ इदं सूत्रं प्रवर्तते इति दीक्षितेन मनोरमायाम् उक्तम्। किन्तु मनोरमो मार्थदेहम् इति प्रतिज्ञातं नागेशभट्टेन। अतएव नागेशभट्टः कथयति दीक्षितोक्ता वृत्तिः न समीचीना तस्मात् कीदृशी वृत्तिः तावत् करणीया। मया पूर्वमेव उक्तं समग्रस्यापि कारक प्रकरणस्य नूतना वृत्तिः मया लिखिता। लेखन काले मत् साहाय्यं कृतवती अस्माकम् अत्यन्तं स्नेहस्य पात्रभूता अस्माकं शिष्या राधा बिलेण्डेर्मान् इति। तासां साहाय्येन समग्रस्य कारक प्रकरणस्य शेखर मतानुसारं शेखरोक्त दिशा वा समग्रस्य कारक प्रकरणस्य नूतना वृत्तिः अस्माभिः लिखिता। सा वृत्तिः इदानीं कीदृशी वर्तते अकहितंच सूत्रस्य तां वृत्तिम् अहम् स्मरामि भवतां पुरतश्च अहम् उपस्थापयामि। तर्हि अपादानादि विशेषैः अविवक्षितं कारकत्वेन कर्मत्वेन विवक्षितं च यत् कारकं तत् कर्म संज्ञकं स्यात् एवं भूता वृत्तिः नागेशाभिमता वृत्तिः। अपादानादि विशेषैः अविवक्षितं संबंधत्वेन विवक्षितं च यत् कारकं तत् कर्म संज्ञकं स्यात् इति दीक्षिताभिमता इयं वृत्तिः। तर्हि उभयोः मतम् उभयोः आचार्योः वृत्ति विषये सूत्रार्थ विषये सूत्रस्य वाक्यार्थबोध विषये यत् किमपि वैमत्यम् आसीत् तद् वैमत्यं यथा ग्रंथम यथा प्रमाणम यथा भाष्यम मया तत्र उपस्थापितम्। इदानीं सिद्धांत कौमुद्यां यदि अस्य सूत्रस्य प्रवृत्तिः अपादानादि विशेषैः अविवक्षितत्वे कर्मत्वेन विवक्षितत्वे सति यत् किमपि कारकं तत् कर्म संज्ञकं स्यात्। यदि एवं भूतः अर्थः नागेश मतानुसारम् अस्माभिः अंगीक्रियते तदा नटस्य शृणोति इत्यत्र दोषः मया ह्यः उद्भावितः। नटस्य शृणोति इत्याकारकं वाक्यम् अस्मिन् वाक्ये मया तावत् दोषः उद्भावितः। कस्मिन् पक्षे यदा अपादानादि विशेषैः अविवक्षितं कर्मत्वेन विवक्षितं च यत् कारकं तत्कारकं कर्म संज्ञकं स्यात् एवं भूतः वाक्यार्थबोधः यदि सूत्रस्य अस्माभिः स्वीक्रियते तदा नटस्य शृणोति इत्यत्र नट इत्यत्र नटस्य अपादानत्वेन अविवक्षितत्वं नटे वर्तते। एवं च यदि नटस्य कर्मत्वेन विवक्षितत्वं नटस्य तदा अकहितंच सूत्रस्य प्रवृत्तिः अत्र प्राप्ता।
पूर्वं पुनः अहं कथयामि अकहितञ्च सूत्रस्य प्रवृत्तौ किं बीजं कथं भूतः वाक्यार्थबोधः अपादानादि विशेषैर अविवक्षितं कर्मत्वेन विवक्षितं च यत्कारकं तत्कर्म संज्ञकं स्यात्। यदि एवं भूतः सूत्रार्थः अस्माभिः अनुष्ठीयते तदा नटस्य शृणोति इत्यादौ नटे अपादानत्वस्य अविवक्षा वर्तते। यदि नटस्य कर्मत्वेन विवक्षा क्रियते तदा गीतद्वारा नटस्य कारकत्वस्य क्रियाजनकत्वस्य सत्वात् अत्र नटस्य अकहितञ्च सूत्रेण कर्म संज्ञा प्राप्ता। प्राप्तायाः कर्म संज्ञायाः वारणं कथं करणीयम् इत्यस्मिन् विषये सिद्धान्त कौमुद्यां दीक्षितस्तावत् इदानीं वदति तमेव वाक्यम् अहं भवतां पुरतः उपस्थापयामि। दीक्षितेन किम उक्तं कीदृशं वाक्यमुक्तं जेन नटस्य शृणोति इत्यत्र अकहितञ्च सूत्रस्य प्रवृत्तिः न स्यात्। अतएव मनोरमा ग्रन्थे दीक्षितेन उक्तं नटस्य शृणोति इत्यत्र कथम अकहितञ्च सूत्रं न प्रवर्तते तदा दीक्षितस्तावद् वदति सिद्धान्त कौमुद्यां यत् दुहियाच पच दंड रुधि प्रक्षि चिरी ची ब्रू जी सास मथमुसाम कर्मयुग स्यात् अकथितं तथा स्यान्निहि कृशवहाम इति कारिका सिद्धांत कौमुद्यां दीक्षितेन उक्ता इयं कारिका। भवन्तः सर्वे इमां कारिकां जानन्त्येव। दुहियाच पच दंड रुधि प्रक्ष ची ब्रू सास जी मथ मुसाम कर्मयुग स्याद अकथितं तथा स्यान्निहि कृशवहाम। एतस्याः कारिकायाः तत्र किं प्रयोजनं किमर्थम इयं कारिका दीक्षितेन उक्ता एतस्मिन् विषये अहम् आदौ प्रतिपादयामि तदनन्तरं नागेशाभिप्रायं प्रकटयिष्यामि। दीक्षितस्तावत् इच्छति यदि अपादानादि विशेषैर अविवक्षितं कर्मत्वेन विवक्षितं च यत्कारकं तदेव कर्म संज्ञकं। यदि अकहितञ्च सूत्रस्य एवं भूतः वाक्यार्थबोधः अस्माभिः विद्वद्भिः अनुष्ठीयते तदा नटस्य शृणोति इत्यत्र गीतद्वारा नटस्य श्रवणक्रियाजनकत्वेन कारकत्वम् एवञ्च अत्र नटे अपादानत्वस्य सर्वथा अप्रसक्तिरूपा अविवक्षा च वर्तते। यदि नटस्य कर्मत्वेन विवक्षा क्रियते तदा नटस्य अकहितञ्च सूत्रेण कर्म संज्ञा प्राप्ता। तर्हि प्राप्तायाः कर्म संज्ञायाः कथं वारणं करणीयं कथं वारणीयं कर्म संज्ञायाः वारणं कथं करणीयम् एतस्मिन् विषये दीक्षितस्तावत् सिद्धान्त कौमुद्यां ब्रवीति यत् इदं सूत्रं सर्वेषु धातुषु न प्रवर्तते परिगणितेषु धातुष्वेव इदं सूत्रं प्रवर्तते। अतएव नटस्य शृणोति इत्यादौ येषां धातूनां परिगणनं यस्मिन् यस्मिन् धातु योगे इदं सूत्रं प्रवर्तते। यथा दुहि दुह धातुः याच धातुः पच धातुः दंड धातुः रुध धातुः प्रक्ष ची ब्रू सास जी मथ मुस एवं च निह्री कृशवः एवं भूताः तत्र धातवः सन्ति येषां धातूनां प्रयोगे इदं सूत्रं प्रवर्तते। नटस्य शृणोति इत्यादौ न परिगणितेषु कश्चित् धातुः वर्तते परिगणितेषु धातुषु कश्चित् अन्यतमः धातुः न वर्तते यत् धातुपद प्रयोगे इदं सूत्रं प्रवर्तेत। अतः सूत्रस्य वृत्तौ इदं योज्यं यद दुहियादि परिगणितेषु धातुषु सत्सु अपादानादि विशेषैर अविवक्षितं कर्मत्वेन विवक्षितं च यत् कारकं तदेव कारकं कर्म संज्ञकं स्यात् सति दुहियादि धातुषु प्रयोगे। यदि वृत्तौ एवं सर्वं निविश्य सूत्रस्य वाक्यार्थबोधः क्रियते तदा निश्चितं नटस्य शृणोति इत्यादौ कर्म संज्ञा नटस्य न भविष्यति। पुनः अहम वृत्तिं नूतनां वृत्तिम् अहम भवतां समक्षम उपस्थापयामि। दुहियादि धातु पद प्रयोगे अपादानादि विशेषैर अविवक्षितं कर्मत्वेन विवक्षितं च यत् कारकं तत्कारकं कर्म संज्ञकं स्यात्। एवं भूता वृत्तिः एवं भूत वाक्यार्थबोधः यदि अनुष्ठीयते तदा नटस्य शृणोति इत्यादौ न दोषः। यतोहि दुहियादि धातु
प्रयोगे एव इदं सूत्रं प्रवर्तते। दुह्यादि धातु प्रयोगः यदि नास्ति नटस्य शृणोसि इत्यत्र परिगणित धात्वतिरिक्त धातुः इदानीं प्रयुज्यते श्रु धातुः। अतः श्रु धातु प्रयोगे सति इदं सूत्रं न प्रवर्तते। कथम अपादानादि विशेषै विशेषस्य अविवक्षा वर्तते। यतो हि अविवक्षा तावत् द्वेधा भवति। सर्वथा प्राप्ति पूर्विका अविवक्षा, सर्वथा अप्राप्ति पूर्विका च अविवक्षा। कस्यचित् अपादानादि विशेषस्य कस्यचित् कारकस्य अप्राप्तिश्चेत् तदा सापि अविवक्षा पदेन ग्राह्या। अतः नटस्य श्रोणित्य इत्यादौ न अपादानं प्राप्तं न वा संप्रदानं प्राप्तं न वा अधिकरणं प्राप्तम्। अतः संप्रदान अपादान अधिकरण एतद् अन्यतमस्य अप्राप्ति रूपा अविवक्षा नटे वर्तते। किंच कर्मत्वेन विवक्षा यदि क्रियते संबंधत्वेन अविवक्षायां, कर्मत्वेन विवक्षायां यदि नटस्य कर्मत्वेन विवक्षा क्रियते अपादानत्वादि सर्वथा अविवक्षितत्वे केन रूपेण विवक्षा इति जिज्ञासायां कर्मत्वेन गृहाण इति नागेशोक्त दिशा नटस्य यदि कर्मत्वेन विवक्षा क्रियते तदा एतस्य सूत्रस्य प्रवृत्तौ सत्यां नटं शृणोति प्रयोगापत्तिः नटस्य शृणोति रूपं न स्यात्। अतः दुह्यादि परिगणित धातु पद प्रयोगे एव इदं सूत्रं प्रवर्तते इति वक्तव्यम् इति आदौ मनोरमायां मूल सिद्धांत कौमुद्यां च दीक्षितेन एतत् सर्वं प्रतिपादितं। किन्तु नागेशः इदानीं कथयितुम् इच्छति यत् नटस्य इत्यत्र मन्येहं परिगणित धात्वतिरिक्तस्य धातु पदं प्रयुज्यते। परिगणितेषु धातुषु अन्यतमः कश्चित् धातुः नास्ति तद्भिन्नः श्रु धातुः वर्तते। अतः श्रु धातु घटित शृणोति पद प्रयोगे न अकथितं च सूत्रं प्रवर्तते इति सत्यम् इति नागेशेन इदानीं प्रतिपादितं। किन्तु नागेशः विचारयितुम् इच्छति नटस्य इति कारकत्वम् अस्ति न वा इति आदौ विचारयति। यतो हि मया पूर्वमुक्तं न हि द्वारेण द्वारिणः अन्यथा सिद्धत्वं। यदि नटस्य गीतद्वारा श्रवणक्रियाजनकत्वं वर्तते तदा नटस्य अन्यथा सिद्धत्वं नास्ति। श्रवणक्रियानिष्ठ या जनकता नटे वर्तते सा जनकता सा कारणता अन्यथा सिद्ध विशिष्टा नास्ति अपितु अन्यथा सिद्धत्व रहिता इयं रूपिता या जनकता वर्तते सा जनकता नटे वर्तते अन्यथा सिद्ध शून्यत्व विशिष्टा इयं जनकता। कथम न हि द्वारेण द्वारिणः अन्यथा सिद्धत्वं। न हि द्वारेण द्वारिणः अन्यथा सिद्धत्वम् इत्यत्र का वाचो युक्तिः एतस्मिन् विषये नागेशः शेखरग्रन्थे इदानीं प्रतिपादयितुम् इच्छति। अहम शेखरं पठामि भवन्तः विद्वांसः इदानीं शृण्वन्तु। कारकम् इति प्रतीकम् उद्धृत्य नागेशः लिखति अपादानादि विशेषैर अविवक्षितं कारकमिति यत् तो कारकमिति वृत्तौ यद् पदम् आगतं तत्पदम् इदानीम् उद्धृत्य नागेशः लिखति कारकम् इत्यस्य अर्थः क्रियाजनकम्। क्रियाजनके एव इदं सूत्रं प्रवर्तते। तर्हि नटस्य शृणोति इति नट पदार्थः क्रियाजनकः अस्ति न वा इति विचारेत्। तदा कथयति नन्नेवं नटस्य शृणोति इत्यादौ अतिप्रसंगः। कथम अतिप्रसंगः नटस्य शृणोति इत्यादौ? यतो हि नागेशः मनसि एवं जानाति यद् अयं नटः श्रवणक्रियायाः जनकः। यदि श्रवणक्रियायाः जनकः अयं नटः अपादानत्वादि विशेषेण अविवक्षितः अयं नटः किंच कर्मत्वेन विवक्षितश्च अयं नटपदार्थः क्रियायाः जनकश्च अयं नटपदार्थः तदा अत्र अतिप्रसंगः। अतएव नागेशः कथयति नन्नेवं यदि क्रियाजनकं कारकं तत् कर्म संज्ञकं भवति अपादानादि विशेषैः अविवक्षितत्व परिस्थितौ तदा नटस्य शृणोति इत्यादौ अतिव्याप्तिः। क्यों कथमिति कथम अविवक्षा वर्तते अपादानत्वं कथम अविवक्षितं संप्रदानत्वं कथम अविवक्षितं तदा नागेशः कथयति सर्वथा तत्र तद अप्राप्ते। सर्वथा तत्र तद अप्राप्ते। तत्र नटे इत्यत्र सर्वथा न अपादानत्वं प्राप्तं न वा संप्रदानत्वं प्राप्तं न वा अधिकरणत्वं प्राप्तम्। अतः सर्वथा अप्राप्ति रूपा या अविवक्षा सा अविवक्षा तत्र नटे विद्यते। यदि तादृशस्य नटस्य
कर्मत्वेन विवक्षा क्रियते तदा अतिप्रसंगः तदवस्था तादृशम् अतिप्रसंगम कर्म संज्ञायाः अतिप्रसंगः प्राप्तः तम अतिप्रसंगम वारयितुम् इदानीं कथयति अयं नटः क्रियाजनकः कथं तदा कथयति गीतद्वारा तस्य क्रियाजनकत्वम् गीतद्वारा नहीं द्वारेण द्वारिणः अन्यथा सिद्धत्वम् अतः अन्यथा सिद्धत्व रहित क्रियाजनकः अयं नटः तस्मात् अयं नटः अपादानत्वादि अविवक्षितत्व विशिष्टः कर्मत्वेन विवक्षितत्व विशिष्टः क्रियाजनकत्व विशिष्टश्च अतः परिगणितातिरिक्त धातु प्रयोगे यदि सूत्रस्य प्रवृत्तिः स्यात् तस्मात् अत्र अतिप्रसंगः कर्म संज्ञायाः प्राप्तिः सा च कर्म संज्ञा न स्यात् तदर्थम् अत्र देयं किम दुहादि परिगणित धातु सेव इदं सूत्रम प्रवर्तते इदं विशेषणं वृत्तौ देयं दुहादि परिगणित धातुषु एव इदं सूत्रम प्रवर्तते। पुनः नागेश भट्टः इदानीम् आशंकते भवन्तः इदानीं शृण्वन्तु विशेषतः सिद्धांत कौमुद्यां या कारिका आगता कर्मयुक स्यात् अकथितं तथा स्यान्निहि कृष्महाम् इदं वाक्यं सिद्धांत कौमुद्याम् आगतम् तस्यैव पदार्थस्य अकहितं च सूत्रेण कर्म संज्ञा भवति यः पदार्थः कर्मयुक् भवति। पुनः अहं कथयामि भवन्तः सर्वेपि श्रोतारः विद्वांसः सन्ति। कर्मयुक् यः पदार्थः कर्मणा सम्बद्धः यः पदार्थः कर्मयुक् इत्यस्य अर्थः कर्मणा युज्यते यत् तत् कर्म संज्ञकं भवति। तर्हि कर्म संबद्धः यः पदार्थः अपादानत्वेन अविवक्षितः कर्मत्वेन विवक्षितः दुहादि परिगणित तत्तद्धातु प्रयोग विशिष्टः एवं भूतः कश्चित् पदार्थः क्रियाजनकश्चेत् तदा कर्म संज्ञको भवति इति सूत्रार्थः आगच्छति। मन्येऽहं भवद्भिः सर्वैः अवगतं दुहादि परिगणित धातुषु प्रयोगे सति अपादानत्वादि विवक्षितः कर्म संबद्धः कर्मत्वेन विवक्षितः यः कश्चित् क्रियाजनकः कारकस्वरूपः सः कर्म संज्ञको भवति। तर्हि कर्म संबद्धस्यैव कारकस्य क्रियाजनकत्व विशिष्टस्य कर्म संबद्धस्यैव तावत् कर्म संज्ञा भवति। अयं नटस्य शृणोति इत्यत्र अयं नटः दुहादि परिगणित धातु प्रयोगाभावात् इदं सूत्रं न प्रवर्तते इति मन्ये। दुहादि परिगणित धात्वतिरिक्त धातु पदस्य प्रयोगे सति इदं सूत्रं न प्रवर्तते अतएव नटस्य कर्मत्वं न भवति। किंतु अयं नटः नहि कर्म संबद्धः नहि कर्मयुक् वर्तते यतोहि सिद्धांत कौमुदीस्थ कारिकायां दीक्षितस्तावद् ब्रूते कर्मयुक् स्यादकथितं। शृण्वन्तु भवन्तः कर्मयुक् स्यादकथितं तदैव कर्म संज्ञकं भवति। अकथितं यत् कर्मयुक् स्यात् यदि अकथितं चेत कर्मयुक् भवति तदैव कर्म संज्ञको भवति। नटस्य शृणोति इति अयं नटः अकथितम् अपादानत्वादि अविवक्षितत्व विशिष्टः अयं नटः। किन्तु अयं नटः कर्म संबद्धः नास्ति कर्मयुक् नास्ति। अतएव सिद्धांत कौमुद्याम् उक्तं दुहादीनां द्वादशानां नी प्रभृतीनां चतुर्णां कर्मणा यद्युज्यते तदेव अकथितं कर्म संज्ञकं भवति। कर्मणा यद्युज्यते कर्मणा युज्यते इति कर्मयुक् यः कर्मणा युज्यते कर्म संबद्धः यः स एव कर्म संज्ञको भवति। अयं नटः न हि कर्म संबद्धः। नटस्य शृणोति इत्यादौ कथम अयं नटः कर्म संबद्धः न सति तदा भवद्भिः इदानीं वक्तव्यं। भवन्तः इदानीं वदन्तु कर्मपदस्य अनुपादानात् अयं नटः कर्म संबद्धो नास्ति। तर्हि कर्मणः अनुपादानात् अयं नटः न कर्म संबद्धः। यथा गां दोग्धिपयः इत्यत्र
गो पदार्थः पयः इत्याकारकं यत् कर्म वर्तते तत् संबद्धः अयं गो पदार्थः पय पदार्थ संबंधी इति गवि समवाय संबंधेन पयः दोहनात् पूर्वं वर्तते। गवि यदि पयः रसः विद्यते गोरसः तदा रसस्तावद् गुणः गुणगुणिनोः समवायः अतः पयः समवाय संबंधेन गवि वर्तते अतः अयं गो पदार्थः कर्मभूतं यत् तत्त्वं पयः तत् संबद्धः यदि संबद्धः तदा कर्मजुक् अतएव कर्मजुक्तस्य सत्वात् गो पदार्थस्य अकथितञ्च सूत्रेण कर्म संज्ञा भवति। मन्येहं भवद्भिर्ज्ञातं यत् गो पदार्थः कर्म संबद्धः धात्वर्थ व्यापारात् प्राक् यदा गोपः दोहनादि व्यापारं न कृतवान् व्यापारात् पूर्वं गवि पयः तावद् स्थितम् आसीत् अतः संबद्धम् आसीत् पयः अतः पयः इत्याकारकं कर्मपदेन बोध्यः यः पदार्थः सः पदार्थः गोपदार्थ संबद्धः अतः कर्म संबद्धः अतएव कर्मयुक् एवं भूतः कर्मयुक् कश्चित् पदार्थः यदि भवति तदा अकथितञ्च सूत्रं प्रवर्तते। नागेशः इदानीम् इच्छति नटस्य शृणोति इत्यादौ अयं नटः कर्मयुक् नास्ति अतः कर्मयुक्तत्वाभावात् इदं सूत्रं स्वयमेव प्रवृत्तं न भविष्यति किमर्थं परिगणनं कर्तव्यम् इति नागेशस्य प्रश्नः। कर्मयुक्तं कथं नास्ति तदा भवद्भिर्वक्तव्यं कर्मणः अनुपादानात् यथा गान्धोग्धिपयः इत्यत्र कर्मणः उपादानं वर्तते कर्म पयः तस्य उपादानं वर्तते नटस्य शृणोति इत्यादौ न गीतस्य उपादानं कर्मसंज्ञकस्य गीतस्य उपादानं नास्ति। यदि नटस्य गीतं शृणोति इत्याकारकं वाक्यं स्यात् तदा गीतेन अयं नटः संबद्धः स्यात् किन्तु गीतस्य उपादानमेव नास्ति अतः कर्मसंज्ञकस्य पदार्थस्य गीतस्य अनुपादानात् अयं नटः न कर्मयुक् कर्म संबद्धः अतः कर्म असंबद्धस्य नटस्य कर्म संज्ञा अकथितञ्च सूत्रेण न प्राप्ता किमर्थं दुहियाच पचदन्निरुधि प्रक्षिचीब्रू मथमुषाम इत्याकारकं द्वादशानां धातूनां परिगणनं निः कृष्णमहामिति चतुर्णां धातूनां वा परिगणनं द्वैरास्येन धातूनां परिगणनं कथं क्रियते नटस्य शृणोति इत्यादौ न दोषः कर्मणः अनुपादानात् अयं नटः क्रियाजनकत्वेपि अपादानादि विशेषैः अविवक्षितत्वेपि कर्मत्वेन विवक्षितत्वेपि अयं नटः कर्मयुक् न वर्तते अतः युक्त्वाभावात् अस्य नटस्य कर्म संज्ञा न भविष्यति किमर्थं दुहियाच पचदण्ड चीब्रू सास्युमथमुषां द्वादशानां चतुर्णां धातूनां वा परिगणनं कथं क्रियते इति प्रश्नः नागेशस्य वर्तते। तदा नागेशः कथयति सत्यं सत्यं श्रीमद्भिः प्रतिपाद्यते अयं नटः कर्मयुक् नास्ति किन्तु कर्मयुक् इति अंशः परिगणनादेव लभ्यते। यत् परिगणनं वर्तते दुहियाच पच दण्ड चीब्रू इत्याकारकं यत् परिगणनं वर्तते तत् परिगणने एव कर्मयुक् स्याद कथितम् इत्याकारकं वाक्यम् उक्तं वर्तते अतः अयं कर्मयुक् इति अंशः परिगणन लभ्यः। अतः यदि कर्मयुक्त्वाभावात् न कर्म संज्ञा भवति तदा वक्तव्यं परिगणनादेव कर्म संज्ञा न भवति। कर्मयुक्त्वाभावात् आहोषित परिगणनस्य सत्वात् इति एकमेव तावत् प्रतिपादनम् अतएव नागेशः कथयति न च तस्य नटस्य कर्मयुक्त्वाभावः तदा तदंशस्यापि तदंशः कर्मयुक् इत्याकारकः अंशः परिगणन लभ्यः। यदि परिगणनं न क्रियते तदा कर्मयुक् इत्यस्य लाभो न भविष्यति। यतोहि दुहियाच पचदण्ड इत्यादि द्वादश संख्याका धातवः ये सन्ति चत्वारः धातवः नीः कृषि ये सन्ति तेषु सर्वेषु धातुष्वपि
कर्म संबद्ध सर्वत्र दृश्यते। अतः परिगणन द्वारैव कर्मयुक् इत्याकारकः अंशः लभ्यते। अतः यदि परिगणनं न स्यात् कर्मयुक् इत्यस्य लाभः न स्यात्। अतः अवश्यं परिगणनं करणीयं। यदि परिगणनं क्रियते तदा नटस्य शृणोति इत्यादौ न दोषः। परिगणनस्यैव इदं फलं यतो हि कर्मयुक् अयम् अंशः परिगणन लभ्यः। यदि कर्मयुक् इत्यस्य फलं चेत् तदा परिगणनस्यापि इदमेव फलं न अतिरिक्तं फलं देयम्। अतएव नागेशः दीक्षितं तावत् अनुमोदयति। दीक्षितेन परिगणनस्य यत् प्रयोजनं तावत् दत्तं नटस्य शृणोति तत् प्रयोजनं सर्वथा भाष्यानुमोदितं भाष्येन प्रमाणितम्। अतः अवश्यं दीक्षितेन यत् प्रतिपादितं तत् सम्यक् प्रतिपादितं, तत्र काचित् क्षतिः नास्ति। अतएव परिगणनम् आह दुह्याच पच दंड इत्यादि अवतरणं तावद् दत्तवान् नागेश भट्टः। अवतरणस्य प्रयोजनं तावद् दत्तवान्। अवतरणं किमर्थं दुह्यात् इत्यादि सर्वं प्रतिपादितं। किन्तु इदानीं कर्मयुक्तत्वं किं, कर्मयुक्तं नाम किम् इति प्रतिपादयितुं नागेशः इच्छति। किं नाम कर्मयुक्तं? यदि कर्मयुक्तं नाम कर्मसम्बद्धत्वं कर्मयुक्त्वं तर्हि कर्मणा सह जस्य पदार्थस्य अकहितञ्च सूत्रेण कर्मसंज्ञा चिकीर्षिता तस्मिन् पदार्थे कस्यचित् कर्म पदार्थस्य यः संसर्गः तत्संसर्गेण सम्बद्धत्वमेव कर्मयुक्त्वम्। यल्लक्षणं मया कृतं मन्येऽहं सर्वैः अवगतम्। यस्य कर्मसंज्ञा अकहितञ्च सूत्रेण चिकीर्षिता तस्मिन् पदार्थे कर्म संज्ञकस्य कस्यचित् पदार्थस्य यो हि संसर्गः तत्संसर्गेण कर्म संज्ञक पदार्थस्य यः संबद्धता स एव संबद्धत्वं कर्मयुक्त्वम्। अतएव नागेशः कथयति कर्मयुक्तता कीदृशी ग्राह्य? धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं अपेक्षितं यस्य कथितञ्च सूत्रेण कर्म संज्ञा विवक्षिता तस्मिन् आहोसित धात्वर्थ व्यापारानन्तरं कर्मयुक्त्वं कर्म संबद्धत्वं ग्राह्यम्। तर्हि नागेशः कथयति ब्रू धातुं सास अनुशिष्टौ इति धातुञ्च परित्यज्य ब्रूयि व्यक्तायां वाचि सासु अनुशिष्टौ इति धातुद्वयं परित्यज्य सर्वेष्वपि धातुषु 10 धातुषु तर्हि 12 धातवः सन्ति। तेषु 12 धातुषु धातुद्वयं परित्यज्यते। दुह्याच पचदण्ड इत्यादि 12 धातवः ये सन्ति तेषु 12 धातुषु अन्यतमेषु धातुद्वयं परित्यज्यते। एकस्तावत् धातुः ब्रू धातुः, एकस्तावत् धातुः सास धातुः। सास अनुशिष्टौ ब्रू व्यवक्तायां वाचि इति धातुद्वयं परित्यज्य एतद् भिन्नेषु एतद् अतिरिक्तेषु 10 धातुषु सर्वत्र धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं कर्मयुक्त्वम् अपेक्षितम्। एतद् विषये ब्रू धातु विषये सास धातु विषये धात्वर्थ व्यापारानन्तरं कर्तृवृत्ति ही यह धात्वर्थ व्यापारः तद व्यापारानन्तरं कर्म संबद्धत्व रूपं कर्मयुक्त्वं ब्रू सासु एतद् धातुद्वय विषये विवक्षितम्। मन्येऽहं सर्वैः अवगतम्। 10 धातुषु धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्व रूपं कर्मयुक्त्वम् अपेक्षितम्। धातुद्वये धात्वर्थ व्यापारानन्तरं कर्मयुक्तत्वं तावदपेक्षितम्। यदि धात्वर्थ व्यापारानन्तरं कर्मयुक्तत्वम् अपेक्षितं ब्रू धातु विषये यथा अब ब्रूते यत्र अग्रे वाक्यम् आगमिष्यति माणवकं धर्मं ब्रूते माणवकं धर्मं शास्ति। तर्हि माणवकं धर्मं ब्रूते इत्यत्र माणवके धर्मस्य कश्चन कर्म संज्ञकस्य धर्म पदार्थस्य कश्चन संसर्गः नासीत्। यदि धात्वर्थ व्यापारात् देवदत्तः कश्चित् गुरुः माणवकं धर्मं ब्रूते इत्यत्र
देवदत्त वृत्ति यह व्यापार कथन रूप व्यापार धर्म प्रतिपादन रूप व्यापार तादृश धर्म प्रतिपादन धर्म विषयक प्रतिपादन रूप व्यापारात् प्राक् मानव के धर्म पदार्थ से कश्चन संसर्गः नास्ति। धर्म विषयक ज्ञानवान अयम माणवकः नासीत्। यदा कश्चित् गुरुः चैत्रः माणवकं प्रति धर्मं ब्रूते तदा कर्तृवृत्ति व्यापारानन्तरम् अयं माणवकः धर्म विषयक ज्ञानवान भवति। तस्मात् स्वविषय ज्ञानवत्व संबंधेन अयम माणवकः धर्म संबंधी धर्म कर्म संज्ञकस्य धर्म पदार्थस्य संबद्ध अयम माणवकः स्वविषय ज्ञानवत्वेन इत्याकारकः अयम संसर्गः जेन संसर्गेण कर्मयुग भवति सः संसर्गः धात्वर्थ व्यापारानन्तरम् आगच्छति। एवमेव माणवकं धर्मं शास्ति। माणवक धर्म से आचरणं न ही अयम माणवकः धर्मम् आचरति। अतः गुरुः तं शास्ति। अतः कथं नाचरति एतस्माद् व्यापारात् प्राक् धर्म विषयक ज्ञानवान नासीत्। अतः स्वविषय ज्ञानवत्व रूपः यः संसर्गः सः संसर्गः देवदत्त वृत्ति व्यापारात् नासीत्। देवदत्त वृत्ति व्यापारानन्तरम् अयं माणवकः धर्म विषय ज्ञानवान। अतः ब्रूसासु एतद् धातुद्वय विषये धात्वर्थ कर्तृवृत्ति धात्वर्थ व्यापारानन्तरम् एव तत्कर्म संबद्धत्वम्। अन्येषु दश धातुषु सर्वत्र धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वम्। यथा भवद्भिः इदानीं विज्ञेयम् यथा गाम दोग्धिपयः इति उदाहरणम् अहं भवतां पुरतः उपस्थापयामि। गाम दोग्धिपयः इत्यत्र गोपः गाम दोग्धिपयः गोपवृत्तिः यः व्यापारः त्याजन रूपं यः रूप व्यापारः त्याजयति अयं गोपः गौस्तावत् पयः त्यजति। यः त्याजनभूतः व्यापारः गोपवृत्ति व्यापारः तद व्यापाराद प्रागपि गवि पयसः संबद्धत्वमासीत्। इदं पयः गो संबद्धमासीत्। अतः धात्वर्थ गोपवृत्ति धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्व रूप कर्म युक्तस्य सत्वे इदं सूत्रम् अतएव प्रवर्तते। अतएव इदानीं नागेशः एतत् सर्वं मनसि कृत्य लिखति। नागेशः कथयति धात्वर्थ व्यापारात् प्राक् धात्वर्थ व्यापारानन्तरं वा तत्संबद्धत्वं कर्म संबद्धत्वम् एव कर्मयुक्त्वम्। तत्र परिगणितेषु धातुषु मध्ये 10-12 धातुषु मध्ये ब्रूय सासि अतिरिक्ते ब्रू धातुं परित्यज्य सास धातुं च परित्यज्य धात्वर्थ व्यापारात् सर्वत्र प्रागेव संबद्धत्वम्। किंतु ब्रू धातु विषये सास धातु विषये कर्म संबद्धत्वं तदनन्तरं धात्वर्थ व्यापारानन्तरं तत्संबद्धत्वं बोध्यम। मन्येहं का शेखरोक्त वाक्यस्य अभिप्रायं सर्वे तावत् ज्ञातवन्तः। यतो हि धात्वर्थ व्यापारानन्तरं केवलं ब्रूधा सासु धातु विषये धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्व रूपं कर्मयुक्तं तत्र दुहादि धातु विषये। किन्तु इदानीं नागेशः किमप्यपूर्वम् इदानीं वक्तुम् इच्छति। नागेशः कथयति सति संभवे इयं पंक्तिः आगता सति संभवे प्राक् धात्वर्थ व्यापारात् प्राक् तत्संबद्धत्वम् एव ग्राह्यम्। यदि संभवश्चेत् दुहादि धातुषु मध्ये यदि संभवश्चेत् तदा धात्वर्थ व्यापारात् प्राक् एव कर्म संबद्धत्व रूपं कर्म युक्तं ग्राह्यम्। यथा गवि इदं पयः दोहन व्यापारात् प्राक् संबद्धमासीत् तथैव सति संभवी यदि संभवं नास्ति धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं संभवं नास्ति तदा संभवाभावे असंभवे
धात्वर्थ व्यापारानंतरम कर्म संबद्धत्वं ग्राह्यम यथा अविनीतम विनयम याचते इत्याकारकम वाक्यम आगत। अविनीतम विनयम याचते, यदि अविनीतम विनयम याचते इत्याकारकम वाक्यम तर्हि कर्म संज्ञकः पदार्थः विनयः। यह विनयः वर्तते विनय पदार्थः सेवाभावः, सः सेवाभावः यः विनय पदार्थः सः विनयः पदार्थः तत्र अविनीते नासीत्। अविनीत धात्वर्थ व्यापारात् प्राक् कश्चित् जनः चैत्रः अविनीतं विनयं याचते। याचकः यः चैत्रः तद वृत्तिः यः याचन रूप व्यापारः तद व्यापारात् प्राक् अयं विनयः अविनीतेन विनय पदार्थः अविनीतेन आसीत्। अतः अविनीतः विनम्र विनय संबद्धः नासीत्। अतः कर्मयुक्त्वं धात्वर्थ व्यापारात् प्राक् कर्मयुक्त्वं असंभवम्। यतो हि धात्वर्थ व्यापारात् याचन व्यापारात् प्राक् अयम् अविनीतः विनम्रवान् विनयवान् न वर्तते, अतएव तं प्रति विनयं याचते चैत्रः। अतः अत्र धात्वर्थ व्यापारात् प्राक् विनय रूपस्य पदार्थस्य अविनीतं प्रति सर्वथा संबद्धत्वम् असंभवम्। अतः असंभवे अत्र धात्वर्थ व्यापारानन्तरं ग्राह्यं कर्मयुक्त्वम्। यदि संभवं चेत् संभवः सति संभवे, यदि संभवश्चेत् तदा दुहादिषु 10 धातुषु मध्ये सर्वत्र व्यापारात् प्राक् कर्म संबद्धत्व रूप कर्मयुक्त्वं ग्राह्यम्। अतएव कर्मयुक्त स्याद् अकथितं तथा स्यान्निहिरी कृष्णबहाम इति दीक्षितेन उक्तम। कर्मयुक्त स्यात्, यदि अकथितम अविवक्षितम कर्मयुक्त स्यात् तदैव कर्म संज्ञकम भविष्यति। यदि अविवक्षितम कर्मयुक्त न भविष्यति तदा कर्म संज्ञकम न भविष्यति। कर्मयुक्त इत्यस्य परिभाषणं मया शेखरोक्त दिशा कृतम्। किंतु इदानीं भवतां पुरतः अस्माकं ये गुरुचरणाः बभूवुः तैः किम् अत्र अध्यापितः अत्र विषये। सति संभवे धात्वर्थ व्यापारात् प्राक् तत्संबद्धत्वं कर्म संबद्धत्वं कर्मयुक्त्वं ग्राह्यं यथा गाम दोग्धिपयः। गोपवृत्ति दोहन व्यापारात् प्राक् पयः इत्याकारकं यत् वर्तते तत्संबद्धता गवि वर्तते समवाय संबंधेन। अतः समवाय संबंधेन इदं पयः गवि गो संबंधी गो पदार्थ संबंधी धात्वर्थ व्यापारात् प्रागिति। अतः सति संभवे धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वस्य उदाहरणं मया दत्तम। किंतु अविनीतं विनयं याचते इत्याकारकम् उदाहरणं ग्रंथे यदागतम तद्धात्वर्थ व्यापारानंतरम अत्र संभवं नास्ति, सर्वथा असंभवम्। यदि अयम् अविनीतः विनयवान् स्यात् तर्हि याचनं सर्वथा असंगतं स्यात्। अतः अतएव अत्र संभवं न वर्तते कर्म संबद्धत्वमिति। अतएव असंभवस्य इदम् उदाहरणं ग्रंथे आगतं वर्तते। किंतु गुरुचरणैः पंडित प्रवरैः विद्वद्धौरेयैः अस्माकं गुरुचरणैः पंडित राम मनोहर मिश्र महाभागैः जेषां सन्निधे संपूर्णं व्याकरण शास्त्रम् अहम् अधीतवान् तेषां चरणौ पौनः पुण्येन सर्वदैव नतिम् अहं समर्पयामि। तैः अत्र विषये अध्यापितः किं तत्त्वम् अध्यापितं तैरुक्तं सति संभवे इति विशेषणं व्यर्थम्। शेखरकारेण सति संभवे प्राक् तत्संबद्धत्वम् इत्यत्र धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं कर्मयुक्त्वं सति संभवे इति सति संभवे यद् विशेषणं दत्तं यस्य विशेषणस्य व्यावर्त्यं तावत् प्रदर्शितं नागेशभट्टेन अविनीतं विनयं याचते इत्यत्र समीचीनं नास्ति गुरुचरणैः तत्र पाठितः। कथं किमर्थं शेखरोक्तं तात्पर्यम् इदानीं न समीचीनं प्रतिभाति कथमिति तैरुक्तं
अयम अविनीतः विनयम जानन्नपि न आचरति। अविनीतम विनयम याचते इत्यस्मिन् वाक्ये यः कश्चित् अविनीतः वर्तते जनः सः अविनीतः विनयम जानाति। तर्हि विनयम जानन्नपि न आचरति अतएव कश्चित् चैत्रः तं प्रति विनयम याचते इति अभिप्रायेण इदम् उदाहरणं तावत् दत्तवान् वर्तते दीक्षितस्तावत् दत्तवान् सिद्धान्तकौमुद्याम्। अविनीतम यः अविनीतः कश्चित् जनः सः जानन्नपि विनयम नाचरति अतएव कश्चित् जनः चैत्रः तं प्रति विनयम याचते। तर्हि विनयस्य संसर्गः तत्र आसीत् धात्वर्थ व्यापारात् प्राक्। धात्वर्थ व्यापारः चैत्रवृत्तिः व्यापारः याचनभूतः व्यापारः तस्माद् व्यापारात् प्राक् अविनीतः विनय विषयकं ज्ञानं तत्र वर्तते। अतः स्वविषयक ज्ञानवत्व संसर्गेण अयम अविनीतः विनयवान्। तर्हि कर्म संबद्धत्वम् अविनीते आगतं धात्वर्थ व्यापारात् प्राक्। तर्हि क्वचिदपि असंभवं न वर्तते। अतः सति संभवे इत्याकारकं जद विशेषणं दत्तवान् नागेशभट्टः तद विशेषणस्य तात्पर्यं न तावत् अस्माभिः अवगम्यते इति गुरुचरणैः तावद् उक्तमासीत् तस्मिन् काले। यथा परम्परं भवतां समक्षं गुरुतत्त्वं मया उपस्थापितम्। यतोहि काश्याम् इदं माहात्म्यं यदि कश्चित् विद्वान् यथा परम्परं न पठति यथा परम्परं गुरुसन्निधौ न तावत् तादृशः अभ्यासः केनचित् विदुषा कृतः तदा यथा परम्परं गुरु परम्परातः प्राप्त तत्त्वम् उपस्थापयितुं न कश्चित् शक्नोति। अतएव गुरुचरणैः यत् प्रतिपादितं तत् मया अनुभूतं यत् तत् इदानीं निगदितम्। अतएव नागेशभट्टः किं लिखति गुरुचरणैः किम् अध्यापितम् एतत् सर्वं मया अत्र उपस्थापितं। तत्र सति संभवे प्राक् धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं कर्मयुक्तम् इति ग्राह्यम्। एतस्य प्रयोजनं किं धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वं कर्मयुक्तम्। देवदत्तः स्थाल्यां गां पयः दोग्धि इत्याकारकं वाक्यम् आगतं वर्तते। देवदत्तः कर्ता स्थाल्याम् अधिकरणकारकं गाम इति अकथितं सूत्रेण विहित कारकं कर्मसंज्ञकम् एवं पयः कर्तुः सूत्रेण विहितं च कर्मसंज्ञकं कारकं तत्सर्वं सम्भूय इदं वाक्यम् आगच्छति देवदत्तः स्थाल्यां गां पयः दोग्धि। अत्र दू धातु प्रयोगे क्रियाजनकत्व विशिष्टस्य अपादानत्वादि अविवक्षितत्व विशिष्टस्य कर्मत्वेन विवक्षितत्व विशिष्टस्य कर्म युक्त विशिष्टस्य गो इत्यस्य यथा कर्म संज्ञा भवति तथैव स्थाल्याम् इत्यस्य कर्म संज्ञा कथं न भवति। स्थाली अपि अधिकरणं तस्य विवक्षा क्रियते अधिकरणत्वस्य विवक्षा क्रियते। भवन्तः इदानीं शृण्वन्तु सावधानेन शृण्वन्तु। स्थाल्यां पयः गां दोग्धि देवदत्तः। तर्हि यथा गोपदार्थः अत्र अपादानत्वेन अविवक्षितः कर्मत्वेन विवक्षितः तस्य कर्म संज्ञा यथा भवति तथा स्थाली इत्यस्यापि अधिकरणत्वेन अविवक्षा कर्मत्वेन स्थाली पदार्थस्य विवक्षा। अतः कर्मयुक्तमपि पय संबद्धः पयः संयोगेन स्थाल्यां वर्तते। अतः संयोग संबंधेन इयं स्थाली पय संबद्धा वर्तते। अतः कर्मयुक्तं दुहादि धातूनां प्रयोगश्च। तर्हि सर्वस्यां तावद् स्थितौ सत्यां सर्वाणि विशेषणानि इदानीं वर्तन्ते। अतः सर्वेषु विशेषणेषु सत्सु अकथितं च सूत्रम् इत्यत्र स्थाली इत्यस्य कर्म संज्ञां कथं न करोति इति प्रश्नः आगतः। स्थाल्यां गां दोग्धि पयः। तदा इदानीम् उत्तरम् अस्माभिः दीयते भवन्तः शृण्वन्तु। स्थाल्याम् अपि कर्म संबन्धः कर्म पयः
पयः इत्याकारकं यत् कर्म तत्संबंधिनी स्थाली कर्म संबद्धा स्थाली वर्तते किंतु धात्वर्थ व्यापारा न वर्तते। गोपवृत्ति यह दोहन व्यापार तस्माद् व्यापारात् प्राक् स्थाल्यां पयः संबंधा नासीत्। अतः धात्वर्थ व्यापारानंतरम गोपवृत्ति धात्वर्थ व्यापारानंतरम पय इत्याकारकस्य कर्म संज्ञकस्य पदार्थस्य संबंधः स्थाल्यां वर्तते। अतएव उक्तम धात्वर्थ व्यापारात् प्राक् यह कर्म संबंधी सएव कर्मयुक्त तस्यैव कर्म संज्ञा भवति। स्थाली धात्वर्थ व्यापारात् प्राक् कर्म संबंधिनी न वर्तते। अतः स्थाली पदार्थस्य दुहादि धातु प्रयोगेपि अधिकरणत्वस्य अविवक्षायां सत्यामपि तस्य कर्मत्वेन विवक्षायां सत्यामपि तत्र कर्मयुक्त्वाभावात् धात्वर्थ व्यापारात् प्राक् कर्मयुक्त्वाभावात् अस्याः स्थालेः स्थाल्याः कर्मसंज्ञा तत्र न भविष्यति। अतएव स्थाल्यां गामदोग्धिपयः इत्यत्र स्थाली इत्यस्य कर्म संज्ञा कथितञ्च सूत्रेण न भवति। यतो हि अत्र धात्वर्थ गोपवृत्ति व्यापारः यः धात्वर्थ दोहन रूप व्यापारः तद् व्यापारानन्तरं पयः संबद्धत्वेन इयं स्थाली वर्तते। अतः अस्याः स्थाल्याः कर्म संज्ञा इदानीं न भवति। अतः यैः कैश्चित् एवं प्रतिपादितं धात्वर्थ व्यापारात् प्राग् वा धात्वर्थ व्यापारानन्तरं वा कर्म संबद्धत्वं चेत् कर्मयुक्त्वं तदा स्थाल्याः इत्यस्य कर्मत्वापत्तिः। अतः यैः कैश्चित् एवं यदुक्तं तत् सर्वथा अपास्तम्। अतः एवमेव ग्राह्यं धात्वर्थ व्यापारात् प्राक् सति संभवे धात्वर्थ व्यापारात् प्राग् एव कर्म संबद्धत्वं ग्राह्यं। तेन गाम पयः दोग्धि स्थाल्याम् इत्यादौ स्थाल्यादेः अधिकरणत्वस्य अविवक्षायां कर्मत्वेन विवक्षायां कर्म युक्त्वाभावात् धात्वर्थ व्यापारात् प्राक् कर्मणः संबद्धत्वाभावात् न अनेन अकथितञ्च सूत्रेण स्थाल्यादेः कर्म संज्ञा इति नागेशभट्टेन अत्र प्रतिपादितम्। इदानीं भवतां पुरतः एकं नवीनं तत्त्वम् उपस्थापयामि। भवन्तः इदानीं शृण्वन्तु। एकं वाक्यं भवतां पुरतः अहम् उपस्थापयामि। भवन्तः सर्वे विद्वांसः शास्त्रेण माणवकं धर्मं ब्रूते इदं वाक्यम् अहं ब्रू धातोः पाठः परिगणितेषु धातुषु वर्तते। दुहियाच पचदंड रुधिची ब्रू सासजी मतमुसाम एतेषु द्वादश धातुषु परिगणितेषु ब्रू व्यक्तायां वाचि इत्यस्य धातोः पाठः वर्तते। तं धातुम् इदानीम् आदाय तद्धातु घटितम् एकं वाक्यम् अहं भवतां पुरतः उपस्थापयामि। तत्र शास्त्रेण माणवकं धर्मं ब्रूते। यदि शास्त्रेण माणवकं धर्मं ब्रूते तदा अत्र अकथितञ्च सूत्रेण कर्म संज्ञा भविष्यति न वा। शास्त्रेण माणवकं धर्मं ब्रूते इत्यत्र माणवकस्य कर्म संज्ञा ब्रू धातु संनियोगे भवति। शास्त्रेण इत्यस्य कर्म संज्ञा करणत्वाविवक्षायां शास्त्रेण शास्त्रं तावत् करणं वर्तते साधनं वर्तते। तर्हि करणत्वस्य अविवक्षायां कर्मत्वेन विवक्षायां ब्रू धातु घटित प्रयोगे किंच धर्म शास्त्रेण माणवकं धर्मं ब्रूते इति कर्म वर्तते धर्मम् इति। तेन कर्म संज्ञक पदार्थेन धर्म पदार्थेन सह शास्त्रस्य संबंधः प्रतिपाद्य प्रतिपादक भावः। शास्त्रं तावत् धर्मस्य प्रतिपादकं धर्मस्तावत् प्रतिपाद्यः। अतः शास्त्रेण माणवकं धर्मं ब्रूते इत्यत्र शास्त्रेण इत्यनेन सह धर्मस्य संसर्गः कर्म संसर्गः प्रतिपाद्य प्रतिपादक भाव। अतः प्रतिपाद्य प्रतिपादक भाव कर्म संसर्गेण अयम् इदं शास्त्रं कर्म संबद्धं। यदि कर्म संबद्धं तदा कर्मयुक्तं। तर्हि करणत्वस्य विवक्षायां कर्मयुक्तत्वे सति कर्मत्वेन विवक्षायां एतस्य कर्म संज्ञा शास्त्रेण इत्यस्य कर्म संज्ञा ब्रू धातु घटिते वाक्ये भविष्यति न वा। यथा माणवकस्य कर्म संज्ञा तदा एतस्य कर्म संज्ञा भविष्यति न वा। अत्र इदानीं विचारः कर्तव्यः। भवन्तः सर्वे विचारयन्तु। शास्त्रेण माणवकं धर्मं ब्रूते इत्याकारकं वाक्यं लोकव्यवहारे आगच्छति तदा शास्त्रेण इत्यस्यापि कर्म संज्ञा कथं न भवति तदा वक्तव्यम्।
अत्र दुहियाच पचदंड रुधि प्रक्ष चीब्रू सासजी मथमुषाम अत्र परिगणितेषु धातुषु तत्र संसर्गोपि कश्चन परिगणितः एव ग्राह्यः। यह संसर्गः कर्मणा साकं निश्चितः संसर्गः स एव संसर्गः ग्राह्यः। माळवकं धर्मं ब्रूते इत्यत्र माळवकेन साकं कर्म संज्ञकस्य पदार्थस्य धर्मस्य संसर्गः स्वविषय ज्ञानवत्व संसर्गः। तर्हि स्वविषय ज्ञानवत्व संसर्गेण धर्म विषय ज्ञानवान अयं माळवकः। अतः माळवकेन साकं स्वविषय ज्ञानवत्व संसर्गेण अयं धर्म कर्म संबद्धः अयं माळवकः। यदि निश्चितस्य संसर्गस्य स्वविषय ज्ञानवत्तीत्याकारकस्य संसर्गस्य यदि ग्राह्य संसर्गस्य ग्रहणं तदा तेनैव संसर्गेण यः कश्चित् पदार्थः कर्म संबद्धः तदैव कर्म संज्ञको भवति। इदं शास्त्रं न हि स्वविषय ज्ञानवत्व संसर्गेण धर्म संबद्धः अपितु प्रतिपाद्य प्रतिपादक भाव संसर्गेण धर्म संबद्धः। अतः अयं संसर्गः कर्मणा यदुज्यते यत् सिद्धांत कौमुद्याम आगतम कर्मणा यत् संबध्यते युज्यते इत्यस्य अर्थः संबध्यते कर्मणा यत् संबध्यते कर्म संबंधाश्रयः यः तस्यैव कर्म संज्ञा। इदं शास्त्रं कर्म संज्ञक पदार्थः धर्मिति तत् संबंधेन संबंधाश्रयः नास्ति। केन संबंधेन स्वविषय ज्ञानवत्व संसर्गेण न अयं तादृश तत्संबंधेन संबंधी अतः एतस्य शास्त्रस्य कर्म संज्ञा न भवति इति उत्तरं तावद् यथा परम्परं गुरुचरणैः यत् प्रतिपादितं तद् इदानीं भवतां पुरतः अस्माभिः उपस्थापितम्। अतएव अन्यत्रापि यथा क्षेत्रे धान्यं याचते अत्रापि अत्र क्षेत्रे धान्यं याचते इदं वाक्यमस्ति। तर्हि क्षेत्रे इत्यस्य कर्म संज्ञा याच धातु घटिते कथं न भवति। अतएव न भवति। यः संसर्गः स्वस्वामी भाव बलिं याचते वसुधाम इत्यस्मिन् वाक्ये बलिना सह वसुधायाः कः संसर्गः स्वस्वामी भावः। यदि स्वस्वामी भाव संसर्गेण कश्चन कर्म पदार्थ संबंधी स एव कर्मजुक् भवति। धान्ये क्षेत्रं याचते अस्मिन् वाक्ये धान्येन सह क्षेत्रस्य धान्येन साकं तावद् संयोग संबंधः न स्वस्वामी भाव संबंधः। यदि संयोग संबंधेन कश्चन कर्म संबंधी तदा सह कर्मजुक् पदेन न ग्राह्यः। अतएव क्षेत्रे धान्यं याचते देवदत्ता अत्र क्षेत्रस्य अधिकरणत्वाविवक्षायां कर्मत्व विवक्षायां कर्म संज्ञा न भवति स्वस्वामी भाव संबंधेन कर्मजुक्त्वाभावात् इति तत्र यथा परम्परं गुरुचरणैः अध्यापितमासीत् तद् इदानीं मया तत्र प्रतिपादितम्। किंच श्रीमद्भिः सर्वैः अधीतम् अध्यापितञ्च विशेषरूपेण अकथितञ्च सूत्रे आपादानादि विशेषैः अविवक्षितं कर्मत्वेन विवक्षितं यत् कारकं तत्कर्म संज्ञकं भवति इति वाक्यमासीत्। तर्हि अपादानादि विशेषैः अविवक्षितम् इत्यत्र अपादानादीति आदिपदेन किं ग्राह्यम्। अपादानादीति आदिपदेन किं ग्राह्यम्। तदा नागेशभट्टः वदति अपादानादि इत्यत्र आदिशब्देन कारकत्रयं ग्राह्यं। भवद्भिः हृदये धारणीयं कारकत्रयमेव। किं कारकम् अपादानादिति आदिशब्देन अपादान संप्रदान अधिकरणान्येव। अपादानादीति आदि शब्देन अपादानं गृह्यते संप्रदानं गृह्यते अधिकरणं च गृह्यते। अपादानादि शब्देन कारकत्रयस्य ग्रहणं त्रीणि कारकाणि गृहीतानि सन्ति अपादान संप्रदान अधिकरणानि। किन्तु क्वचित् टीकासु लिखितं त्रीणि कारकाणि अपादानादि शब्देन न गृहीतानि भवन्ति क्वचित् टीकासु लिखितं वर्तते। नागेशभट्टः वदति अपादानादि शब्देन अपादान संप्रदान अधिकरणान्येव ग्राह्यं न तु करणत्वादिकं न ग्राह्यं। किन्तु क्वचित् टीकासु इदं लिखितं वर्तते अपादानं संप्रदानम् अधिकरणं कर्म करणं कर्ता हेतुः
इति अपादानादि शब्देन सत्य गृहीता भवन्ति। तैरुक्तम टीकासु काश्चित् टीकासु इदम् उक्तम् अपादानं संप्रदानम् अधिकरणं कर्म करणं कर्ता हेतुः इति सप्त पदार्थाः अपादानादि शब्देन गृहीताः इति कासुचित् टीकासु लिखितं वर्तते। तत्सर्वथा असंबद्धम असमीचीनम न ताव आपात रमणीयम सर्वथा त्याज्यम। सिद्धांत भूतम तत्वम किम जद अपादानादि शब्देन ग्राह्यम तदा नागेश भट्टः वदति अपादानादि शब्देनो अपादान संप्रदान अधिकरणान्नेव ग्राह्यम न करणत्वादिकं ग्राह्यम। यदि करणं गृह्यते अपादानादि शब्देन करणं गृह्यते तदा कुत्र दोषः? तदा दोषः देवदत्तः हस्तैः गां दोग्धि पयः स्थाल्याम् इति वाक्यं मया वाक्यम् इदानीम् उच्यते, भवन्तः शृण्वन्तु। देवदत्तः गोपः गोपस्वरूपः देवदत्तः हस्तैः गां पयः स्थाल्यां दोग्धि। अत्र स्थाल्याम् इत्यस्य कर्म संज्ञा न भवति, कर्म धात्वर्थ व्यापारात् प्राक् कर्म संबद्धत्वाभावात्, किंतु करणभूतस्य हस्तैः इत्यस्य कर्म संज्ञा कथं न भवति? हस्तैः इत्यस्य कर्म संज्ञा न भवति कथम? अत्रापि अपादान संप्रदान आदि हस्तैः यंत्रे तावत् व्यवधानम् आगतम् आसीत्। हस्तैः गां दोग्धिपया, तर्हि हस्तैः इति करणत्वाविवक्षायां कर्मत्वेन विवक्षायाम् एतस्य कर्मसंज्ञा कथं न भवति? अतएव न भवति यत् करणभूतम् इदं हस्तं धात्वर्थ व्यापारानन्तरं कर्मयुक्तम्। तर्हि गोपदार्थः एव धात्वर्थ व्यापारात् प्राग कर्मयुक्त। अन्ये सर्वेपि पदार्थाः अन्यानि सर्वाण्यपि कारकाणि धात्वर्थ व्यापारानन्तरम् एव कर्मयुक्तानि। अतः तेषां कर्मयुक्तत्वाभावात् कर्म संज्ञा न भविष्यति। अतः इदं सिद्धांत सिद्धं किं यत् अपादानादि शब्देन केवलं त्रीणि कारकाणि गृहीतव्यानि अपादानं संप्रदानम् अधिकरणं च इति, अन्यत् किमपि कारकं न गृहीतव्यम् इति सिद्धांत कौमुद्याम् अपि सिद्धांत कौमुद्याम् अपादानादि शब्देन यत् प्रतिपादितं तस्य प्रतिपादन विषये नागेशभट्टेन निष्कर्षभूतं तत्त्वम् उपस्थापितं। नागेशभट्टेन श्रीमद्भिः सर्वैः ग्राह्यम् इत्येव सर्वथा विचार्य अहम अग्रे तावत् विचारयितुं यद्यपि इच्छामि, यतो हि अग्रे अकथितञ्च सूत्रस्य आवश्यकत्वम् अस्ति न वा। यद्यपि शब्देन सर्वप्रथमं नागेशभट्टेन अकथितञ्च सूत्रस्य अनावश्यकत्वं प्रतिपाद्य, तथापि शब्देन तस्य आवश्यकत्वं शेखरे प्रतिपादितम्। तर्हि कस्मिन् पक्षे इदं सूत्रं नावश्यकं, कस्मिन् पक्षे च इदं सूत्रम् आवश्यकम्, एतत् सर्वम् अपरस्मिन् दिने अहं तावत् वदिष्यामि, विचारम् उपस्थापयिष्यामि। अहम् अत्रैव उक्त्वा विरमामि। सर्वेपि धन्यवादार्हाः यत् साहाय्यं कृतवन्तः सर्वेपि विद्वांसः। सर्वान् प्रति अहम कार्तज्ञं विज्ञापयामि। अत्रैव अहम विरमामि। धन्यवादार्हाः सर्वान् अहम नमस्करोमि। अत्रैव विरमामि। धन्यवादार्हाः।